भूतम् भवनम् भविष्यत् परिगृहीतमृतेन सर्वम् येन यज्ञस्त्रायते सप्तहोतातम् मे मनः शिव सङ्कल्पमस्तु येन कर्माणि प्रचलन्ति धीराजतो वाचा मनसा चारुयन्ति यत्संवितम् मनः सञ्चरन्ति तम् मे मनः शिव सङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे कृण्वन्ति विदथेषु धीराः यदा पूर्वै यक्षमन्तम् प्रजानाम् तन्मे मनः शिव सङ्कल्पमस्तु यत्प्रज्ञानमुदचेतो धृतिश्च यज्ज्योतिरन्तरमृतम् प्रजासु यस्मान्नरते किञ्चन कर्म क्रियते तन्मे मनः शिव सङ्कल्पमस्तु तुषारथिरश्वानि वयम् मनुष्याण्ये नियुते पशुभिर्वाजिनीवान् कृत्वविष्टै यदतरञ्जविष्ठम् तम् मे मनः शिव सङ्कल्पमस्तु यस्मिन् मृगस्तामयजोगुंषि यस्मिन् प्रतिष्ठारशनाभाविभारा यस्मिग्यश्चित्तकम् सर्वमोतम् प्रजानाम् तम् मे मनः शिव सङ्कल्पमस्तु यदत्र षष्ठम् त्रिशतकम् सुवीर्यै यज्ञस्य गुह्यम् नवनावमायम् दश पञ्च त्रिगुंशतम् यत्परन्तम् मे मनः शिव सङ्कल्पमस्तु यज्जाग्रतो दूरमुदयितु सर्वम् तत्सुप्तस्य तथैवेति दूरङ्गमम् ज्योतिषाम् ज्योतिरेकम् तम् मे मनः शिव सङ्कल्पमस्तु येनेदम् विश्वम् जगतो बभूमये देवाविमहतो जातवेदाः तदेवाग्निस्तद्वायुस्तत्सूर्यस्तदु चन्द्रमास्तम् मे मनः शिव सङ्कल्पमस्तु ये मद्योः पृथिवी चान्तरिक्षम् च ये पर्वताः प्रतिशोदिशश्च येनेदम् जगद्व्याप्तम् प्रजानाम् तम् मे मनः शिव सङ्कल्पमस्तु ये मनोहृदयम् ये च देवा ये दिव्यापो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषे सञ्चरन्तम् तम् मे मनः शिव सङ्कल्पमस्तु अचिन्त्यम् चाप्रमेयम् च व्यक्ताव्यक्तपरम् च यत् सूक्ष्मात् सूक्ष्मतरम् ज्ञेयम् तम् मे मनः शिव सङ्कल्पमस्तु एका च दश च शतम् च सहस्रम् चायुतम् च नियुतम् च प्रयुतम् चार्बुदम् च न्यर्बुदम् च तम् मे मनः शिव सङ्कल्पमस्तु ये पञ्च पञ्चादश शतकम् सहस्रमयुतम् न्यर्बुदम् च ये अग्निचित्तेष्टकास्तागुम् शरीरम् तम् मे मनः शिव सङ्कल्पमस्तु वेदाहमेतम् पुरुषम् महान्तमादित्यवर्णम् तमसः परस्तात् यस्य योनिम् परिपश्यन्ति धीरास्तम् मे मनः शिव सङ्कल्पमस्तु यस्यैतम् धीराः पुनन्ति कवयो ब्रह्माणमेतम् दावृणबिन्दुम् स्थावरम् जङ्गमम् जोराकाशम् तम् मे मनः शिव सङ्कल्पमस्तु परात्परतरम् ब्रह्म तत्परात्परतो हरिः यत्परात्परतो धीशम् तम् मे मनः शिव सङ्कल्पमस्तु परात्परतरम् चैव तत्पराच्चैव यत्परम् यत्परात्परतो ज्ञेयम् तम् मे मनः शिव सङ्कल्पमस्तु या वेदादिषु गायत्री सर्वव्यापे महेश्वरी यज्ञजः सामाथर्वैश्च तम् मे मनः शिव सङ्कल्पमस्तु यो वै देवम् महादेवम् प्रयतः प्रणतश्रुतिः यः सर्वे सर्ववेदैश्च तम् मे मनः शिव सङ्कल्पमस्तु प्रयतः प्रणवोङ्कारम् प्रणवम् पुरुषोत्तमम् ओङ्कारम् प्रणवात्मानम् तम् मे मनः शिव सङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्ययमीश्वरः अकायो निर्गुणो स्यात्त्वा तन्मे
मनःशिवसङ्कल्पमस्तु त्वाभिर्जुष्टन्दनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षम् तन्मे मनःशिवसङ्कल्पमस्तु त्र्यम्बकै यजामहे सुगन्धिम् वृष्टिवर्धनम् गुरुवारुकमिव बन्धनान् मृत्योर्मुक्षेयमामृतात् तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरेण ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ति तन्मे मनःशिवसङ्कल्पमस्तु कैलासशिखरावासम् हिमवद्गिरिसंस्थितम् नीलकण्ठम् च नेत्रम् च तन्मे मनःशिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्तात् सम्बाहुभ्याम् नमति सम्पदत्रैर्त्या वा पृथिवी जनयम् देव एकस्तन्मे मनःशिवसङ्कल्पमस्तु चतुरो वेदानधीजीत सर्वशास्त्रमयम् विदुः इतिहासपुराणानि तन्मे मनःशिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्भकम् मान उक्षन्तमुतमान उक्षितम् मानवदेः पितरम् मोदमातरम् नियामानस्तनवो रुद्ररीरिषस्तन्मे मनःशिवसङ्कल्पमस्तु मानस्तोकेतन ये मान आयुषि मानो मानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितोऽवधीरहविष्मन्तो नमसा विधेमते तन्मे मनःशिवसङ्कल्पमस्तु रतगुम् सत्यम् परम् ब्रह्मपुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरोपाक्षम् निष्टरोपायमे नमो नमस्तन्मे मनःशिवसङ्कल्पमस्तु तद्रुद्राय प्रचेतसे मेढुष्टमाय दव्यसे ओचेर्मशन्तमगुम् हृदे सर्वाख्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विषे मतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठा सदश्च यो निमसदश्च विभस्तन्मे मनःशिवसङ्कल्पमस्तु यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव यैषे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रभिजय्यस्य देवाः यस्य छायामृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनःशिवसङ्कल्पमस्तु रुद्रो अग्नौ यो अप्सुजवोषधेषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तन्मे मनःशिवसङ्कल्पमस्तु गन्धद्वाराङ्गुराधर्षान् नित्यपुष्टाङ्गरेशिणीम् ईश्वरी गुम् सर्वभूतानाम् तामिहो बह्वये श्रियम् तन्मे मनःशिवसङ्कल्पमस्तु मम कञ्चमकञ्चैव पुरुषसो कञ्चयद्विदुः महादेवम् च तत्तुल्यम् तन्मे मनःशिवसङ्कल्पमस्तु य इदगुम् शिवसङ्कल्पगुम् सदाभ्यायन्ति ब्राह्मणाः ते परम् मोक्षम् गमिष्यन्ति तन्मे मनःशिवसङ्कल्पमस्तु ॐ नमो भगवते रुद्राय शिवसङ्कल्पगुम् हृदयाय नमः